श्री नृसिंहकवचम् नृसिंहकवचम् वक्षे प्रह्लादेनोदितं पुरा सर्वरक्षाकरं पुण्यं सर्वोपद्रवनाशनं सर्वसम्पत्करं चैव स्वर्गमोक्षप्रदायकं ध्यात्वा नृसिंहदेवेशं हेमसिंहासनस्थितं विवृतास्यं त्रिनयनं शरदिन्दुसमप्रभं लक्षालिङ्गिता वामाङ्गं विभूति विरूपाश्रितं चतुर्भुजं कोमलाङ्गं स्वर्णकुण्डलशोभितं ऊरोजुशोभितोस्रस्कं रत्नकेयूरमुद्रितं तप्तकाञ्चनसङ्काशं पीतनिर्मलवासनम् इन्द्रादिसुरमौलिस्तस्फुरन्माणिक्यदीप्तिभिः विराजितापदद्वन्द्वं च शङ्खचक्रादिहेभिः एतिभिः गुरुत्माता सविनयं स्तूयमानं मुदान्वितं स्वहृत्कमलसंवासं कृत्वा तु कवचं पठेत् नृसिंहो मे शरः पातु लोकरक्षात्म सम्भवः सर्वगोपिस्तम्भवासं पालं मे रक्षतु ध्वनिं नृसिंहो मे दृशौ पातु सोमसूर्याग्निलोचनः स्मृति मे पातु द्रुहरि मम निर्वय श्रुतिप्रिया नासं मे सिंहनासस्तु मुखं लक्ष्मीमुखप्रियः सर्वव्याद्य विद्याधिपः पातु नृसिंहो रसनां मम वक्त्रं पातु विन्दु वदनः सदा प्रह्लादवन्दितः नृसिंह पातु मे कण्ठं स्कन्दो भूवर्णा अन्तकृत् दिव्यास्त्रशोभितो भुजो नृसिंह पातु मे भुजौ करौ मे देववरदो नृसिंहः पातु सर्वतः हृदयं योगिसाध्यश्च निवासं पातु मे हरिः मध्यं पातु हिरण्याक्षा वक्षः क्षिविदारणः नाभिं मे पातु हरिः स्वनाभि ब्रह्म संस्तुतः ब्रह्माण्डकोटियः कट्यास्यासौ पातु मे कटिं गुह्यं पातु गुह्यानं मन्त्राणां गुह्यरूपदृक् ऊरो मनो भवः पातु जानुनी नरद्रूपकृत् रूपदृक् जङ्गे पातु धराभारहर्ता योऽसौ नृकेसरी सुरराज्यप्रदं पातु पादौ मे नृहरीश्वरः सहस्रशीर्षा पुरुषः पातु मे सर्वशस्तनुं महोग्रः पूर्वतः पातु महावीराग्रजोऽग्नितः महाविष्णुः दक्षिणे तु महाज्वालस्तु नैऋतौ पश्चिमे पातु सर्वेशो दिशि मे सर्वतोमुखः नृसिंह पातु वायुव्यां सौम्यां भूषणविग्रहः ईशान्यां पातु भद्रो मे सर्वमङ्गलदायकः संसारवेदः पातु मृत्युनृकेसरी इदं नृसिंहकवचं प्रह्लादमुखमण्डितं भक्तिमान्यं पठेन्नित्यं सर्वपापैः प्रमुच्यते पुत्रवान् धनवान् लोके दीर्घायुर्पजायते यं यं कामयते कामं तं तं प्राप्नो न संशयं सर्वत्र जयमाप्नोति सर्वत्र विजयी भवेत् भूम्यन्तरिक्षदिव्यानां ग्रहाणां विनिवारणम् इति श्री ब्रह्माण्डपुराणे प्रह्लादोक्तं श्री नृसिंहकवचं सम्पूर्णम् शिवार्पणमस्तु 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 हर हर महादेव।